कारणपरचित्रूपा काञ्चीपुरसीम्नि कामपीठगता काचन विहरति करुणा काश्मीरस्तवककोमलाङ्गलता कञ्चन काञ्चीनिलयम् करधृतकोदण्डबाणश्रीनिपाशम् कठिनस्तनभरनम्रम् कैवल्यानन्दकन्दमवलम्बे चिन्तितफलपरिपोषण चिन्तामणिरेव काञ्चीनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित्सुखाधारा कुटिलकचं कठिनकुचं कुन्दस्मितकान्तिकुङ्कुमच्छायम् कुरुते विहृतिं काञ्च्याम् कुलपर्वत सार्वभौम सर्वस्वम् पञ्चशरशास्त्रबोधन परमाचार्येण दृष्टिपातेन काञ्चीसीम्नि कुमारी काचन मोहयति कामजेतारम् परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रावयमनया पङ्कजसब्रह्मचारिलोचनया ऐश्वर्यमिन्दुमौलेः ऐकात्म्यप्रकृतिकाञ्चिमध्यगतम् ऐन्दवकिशोरशेखरम् ऐदम्बर्यं च कास्ति निगमानाम् श्रुतकम्पासीमानम् शिथिलितपरमशिवधैर्यमहिमानम् कलये पाटलिमानम् कञ्चन कञ्जुकितभुवनभूमानम् आधृतकाञ्चीनिलया आद्यामारूढयौवनाटोपा